శక్తి మహోత్సవం సువర్ణ అవకాశం హైదరాబాద్ లో జరిగే నవగ్రహ హోమాల్లో మీరు పాల్గొనండి। आत्मात्यं गिरिजामति
సహచరా ప్రాణా శరీరం గృహం పూజాతే విషయోపభోగరచన నిద్రా సమాధి స్థితిః సంచార పదయో ప్రదక్షిణ విధి స్తోత్రాణి సర్వాగిరో యద్యత్ కర్మ కరోమి తత్తదఖిలం శంభో తవారాధనం करचरण कृतं वाक्कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितम विहितं वा सर्वमेतत्क्षमस्व जय जय शंभो इति श्रीमच्चंकराचार्य विरचिता शिवमानस पूजा समाप्ताः। चंदनम जाती चंपक बिल्वपत्र
तत्र रचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते कृत्कल्पितं गृह्यताम्। सौवर्णे मणिखण्डरत्नरचिते पात्रे कृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहळकलागीतं च नृत्यं तथा साष्टाङ्गं प्रणति स्तुतिर्बहुविधा एतत् समस्तं मया संकल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मात्यं गिरिजामति सहचरा प्राणा शरीरं गृहं पूजाते विषयोपभोगरचना निद्रा समाधिस्थितिः संचार पदयोः प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरण कृतं वाक्कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितम विहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्री महादेव शंभो। इति श्रीमच्चंकराचार्य विरचिता जीवमानस पूजा समाप्ताः। महापापहरं वन्दे
शिवमेकं परं वंदे शिकाराय नमो नमः वाहनं वृषभोयस्य वासुकिः कंठभूषणं वामे शक्तिधरं कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिंगं पूजयेन् नित्यं यकाराय नमो नमः मानसं हिमजले स्नानं च दिव्यांबरां नानारत्नविभूषितं मृगमदामोदांकितं चंदनं जाती चंपक बिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते कृत्कल्पितं गृह्यतां सौवर्णे मणिखंडरत्नरचिते पात्रे कृतं पायसं भक्ष्यं पंचविधं पयोदधियुतं रंभाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखंडोज्वलं ताम्बूलं मनसामया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरि मृदंग काहलकला गीतं च नृत्यं तथा साष्टांगं प्रणति स्तुतिर्बहुविधा एतत् समस्तं मया संकल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मात्यं गिरिजामति सहचरा प्राणा शरीरं गृहं पूजाते विषयोपभोगरचना निद्रा समाधिस्थितिः संचार पदयोः प्रदक्षिणविधि स्तोत्राणि सर्वागिरो यद्यत् कर्म करोमि तत्तदखिलं शंभो तवाराधनम् करचरण कृतं वाक्कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत् क्षमस्व जय जय करुणाब्धे शंभो इति श्रीमच्चंकराचार्य विरचिता शिवमानस पूजा समाप्ताः।
नमस्ते देव देवेश नमस्ते परमेश्वर नमस्ते वृषभारूढ नकाराय नमो नमः महादेवं महात्मानं महापातकनाशकं स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिंगं पूजयेन्नित्यं यकाराय नमो नमः तमानसं हिमजलै स्नानं च दिव्यांबरां नानारत्नविभूषितं मृगमदामोदांकितं चंदनं जाती चंपक बिल्वपत्र रचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते कृत्कल्पितं गृह्यतां सौवर्णे मणिखंडरत्नरचिते पात्रे कृतं पायसं भक्ष्यं पंचविधं पयोदधियुतं रंभाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखंडोज्वलं तांबूलं मनसामया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरी मृदंग काहल कला गीतं च नृत्यं तथा साष्टांगं प्रणति स्तुतिर्बहुविधा एतत् समस्तं मया संकल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मात्यं गिरिजामति सहचरा प्राणा शरीरं गृहं पूजाते विषयोपभोगरचना निद्रा समाधिस्थितिः संचार पदयोः प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शंभो तवाराधनम् करचरण कृतं वाक्कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेत
रचिता जीवमानस पूजा समाप्ताः। बहुविधा ये तत्समस्तं मया संग
ప్రభు ఆత్మాత్యం గిరిజామతి సహచర ప్రాణా శరీరం గృహం పూజాతే విషయోపభోగరచన నిద్రా సమాధి స్థితిః సంచార పదయో ప్రదక్షిణ విధి స్తోత్రాణి సర్వా గిరో యత్యత్ కర్మ కరోమి తత్తదఖిలం శంభో తవారాధనం కరచరణ కృతం వాక్కాయజం కర్మజం వా శ్రవణ శివమానస పూజా సమాప్తా।